दक्षिणा परस्परं मिलन्ति ते इत्थं वार्तां कुर्वन्ति। भो कपोत अहं शारिका त्वं किं करोषि। भो शारिके अहं निर्निर्माणं कश्चन एषा कोकिला किं करोति। इदानीं वसन्त ऋतुः अस्ति अहं मधुरं गीत गायामि त्वं कः। अहं गीर्धः अस्मि भोजनस्य अन्वेषणं करोमि त्वं कासि। अहं मनोहरं बुलबुला अहं बालानां पोषणं करोमि त्वं कः। अहं सहेना इदानीं सारिका स्नानं करोति अहं शावकां खादिष्यामि। हा हा हा। भो शयेन एतद् मा कुरु एतद् मा कुरु। सारिका शावका अति कोमलं कोमला सन्ति तत्र मा गच्छ। आमो आमो एतद् पापं मा कुरु। एतद् श्रुत्वा शयनः उत्पत्ति प्रसन्ना भूत्वा हरिणी गायति यही सारिका।